त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्रेषु तटाके वनकूपयो यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पणम् दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिगण्यप्रदानेन एकबिल्वं शिवार्पणम् एकं च बिल्ववृक्षस्य कोटियज्ञफलं भवेत् महादेवस्य पूज्यर्थम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं गयाप्रयागे दृष्ट्या एकबिल्वं शिवार्पणम् उमाय सह देवीनां वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे अपमारकपित्तकौ समीचामकालं दूर्वा अष्टबिल्वः प्रणीतता बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।